श्री गुरु पादुका पंचकम। ओम नमो गुरुभ्यो गुरु पादुकाभ्यो नमः परेभ्यः परपादुकाभ्यः आचार्य सिद्धेश्वर पादुकाभ्यो नमो नमः श्री गुरु पादुकाभ्यः ऐंकार ह्रींकार रहस्ययुक्त श्रींकार गूढ़ार्थ महाविभूत्या ओंकार मर्म प्रतिपादिनीभ्यः नमो नमः श्री गुरु पादुकाभ्याम् होत्राग्निहोत्राग्निहवेश्यहोत्री होमादि सर्वा कृतिभासमानम् यद्ब्रह्मतत्त्वो दधितारिणीभ्यः नमो नमः श्री गुरु पादुकाभ्याम् कामादि सर्वत्रजगारूढाभ्याम् विवेक वैराग्य निधि प्रदाभ्याम् बोध प्रदाभ्याम् द्रुतमोक्षदाभ्याम् नमो नमः श्री गुरु पादुकाभ्याम् अनंत संसार समुद्रसार नौकायिताभ्याम् स्थिर भक्तिदाभ्याम् चाट्याभिसंशोषणवाटवाभ्याम् नमो नमः श्री गुरु पादुकाभ्याम् ओम शांति शांति शांति। श्री गुरु गीता अथ श्री गुरु गीता प्रारंभ। ओम अस्य श्री गुरु गीता स्तोत्र मंत्रस्य भगवान् सदाशिव ऋषिः नानाविधानि छन्दांसि श्री गुरु परमात्मा देवता हम बीजं सह शक्तिः कृंकीलकम् श्री गुरु प्रसाद सिद्ध्यर्थे जपे विनियोगः अथ ध्यानम्। हंसाभ्यां परिवृत्त पत्रकमले दिव्यैर्जगत्कारणे विश्वोत्कीर्णमनेकदेह निलयै स्वच्छन्दमात्मेच्छया तद्योतं पदशा भवन्तु चरणं दीपाङ्कुरग्राहिणं प्रत्यक्षाक्षरविग्रहं गुरुपदं ध्यायेद्विभुं शाश्वतम्। मम चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। सूत उवाच
कैलासशिखरे रम्ये भक्तिसन्धाननायकं प्रणम्य पार्वती भक्त्या शङ्करं पर्यपृच्छत। श्रीदेव्युवाच ॐ नमो देवदेवेश परात्पर जगद्गुरो सदाशिव महादेव गुरुदीक्षां प्रदेहि मे। केन मार्गेण भो स्वामिन् देहि ब्रह्ममयो भवेत् त्वं कृपा कुरु मे स्वामिन् नमामि चरणौ तव। ईश्वर उवाच मम रूपासि देवी त्वं त्वत्प्रीत्यर्थं वदाम्यहम् लोकोपकारकः प्रश्नो न केनापि कृतः पुरा दुर्लभं त्रिषु लोकेषु तच्चिनुष्व वदाम्यहम् गुरुं विना ब्रह्मणान्यत् सत्यं सत्यं वरानने। वेदशास्त्रपुराणानि इतिहासादिकानि च मन्त्रयन्त्रादिविद्याश्च स्मृतिरुच्चाटनादिकं शैवशाक्तागमादीनि अन्यानि विविधानि च अपभ्रंशकराणिह जीवानां भ्रान्तचेतसाम् यज्ञो व्रतं तपोदानं जपस्तीर्थं तथैव च गुरुतत्त्वमविज्ञाय मूढास्ते चरति जना गुरुबुद्ध्यात्मनो नान्यत् सत्यं सत्यं न संशयः तल्लाभार्थं प्रयत्नस्तु कर्तव्यो हि मनीषिभिः गूढविद्या च गन्भाया देहे चाज्ञानसम्भवा उदयः स्वप्रकाशेन गुरुशब्देन कथ्यते सर्वपापविशुद्धात्मा श्रीगुरुपादसेवनात् देहि ब्रह्म भवेद्यस्मात् तत्कृपार्थं वदामि ते। गुरुपादाम्बुजं स्मृत्वा जलं शिरसि धारयेत् सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसा गुरुपादोदकं सम्यक् संसारार्णवतारकम् अज्ञानमूलहरणं जन्मकर्मनिवारणं ज्ञानवैराग्यसिद्ध्यर्थं गुरुपादोदकं पिबेत् गुरुपादोदकं पीत्वा गुरोरुच्चैष्टभोजनं गुरुमूर्ते सदा ध्यानं गुरुमन्त्रं सदा जपेत् काशीक्षेत्रं तन्निवासो जाह्नवी चरणोदकम् गुरुर्विश्वेश्वरः साक्षात् तारकं ब्रह्मनिश्चितम् गुरुपादोदकं यत्तु गयासो सूक्षयो वटा तीर्थराजः प्रयागश्च गुरुमूर्ते नमो नमः गुरुमूर्तिं स्मरेन्नित्यं गुरुना
जपेत् गुरोराज्ञां प्रकुर्वीत गुरोनन्य भावयेत् गुरुवत्र स्थितं ब्रह्म प्राप्यते तत्प्रसादतः गुरुर्ध्यानं सदा कुर्यात् कुलस्त्री स्वपतिर्यथा स्वाश्रमं च स्वजातिं च स्वकीर्तिं पुष्टिवर्धनम् एतत् सर्वं परित्यज्य गुरोरन्यन्य भावयेत् अनन्याश्चिन्तयन्तो मां सुलभं परमं पदम् तस्मात् सर्वप्रयत्नेन गुरोराराधनं कुरु त्रैलोक्यस्फुटवक्तारो देवाद्यसुरपन्नगा गुरुवक्त्रस्थिता विद्या गुरुभक्त्या तु लभ्यते गुकारस्त्वन्धकारश्च ऋकारस्तेजोच्यते अज्ञानग्रासकं ब्रह्म गुरुरेव न संशयः गुकारः प्रथमो वर्णो मायादिगुणभासकः ऋकारो द्वितीयो ब्रह्म मायाभ्रान्तिविनाशनम् एवं गुरुपदं श्रेष्ठं देवानामपि दुर्लभम् हा हा हू गणैश्चैव गन्धर्वैश्च प्रपूज्यते ध्रुवं तेषां च सर्वेषां नास्ति तत्त्वं गुरोः परम् आसनं शयनं वस्त्रं भूषणं वाहनादिकम् साधनेन प्रदातव्यं गुरुसन्तोषकारकम् गुरोराराधनं कार्यं स्वजीवित्वं निवेदयेत् कर्मणा मनसा वाचा नित्यमाराधयेत् गुरुं दीर्घदण्डं नमस्कृत्य निर्लज्जो गुरुसन्निधौ शरीरमिन्द्रियं प्राणं सद्गुरुभ्यो निवेदयेत् आत्मदारादिकं सर्वं सद्गुरुभ्यो निवेदयेत् कृमिकीटभस्मविष्ठा दुर्गन्धिमलमूत्रकम् श्लेष्मरक्तं त्वचामांसं वञ्चयेन्नवरानने संसारवृक्षमारूढा पतन्तो नरकार्णवे येन चैवोद्धृता सर्वे तस्मै श्रीगुरवे नमः गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुरेव परब्रह्म तस्मै श्रीगुरवे नमः हेतवे जगतामेव संसारार्णवसेतवे प्रभवे सर्वविद्यानां शम्भवे गुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः त्वं पिता त्वमच मे माता त्वं बन्धुस्त्वं च देवता संसारप्रतिबोधार्थं
तस्मै श्रीगुरवे नमः। यत्सत्येन जगत्सत्यं यत्प्रकाशेन भाति तत् यदानन्देन नन्दन्ति तस्मै श्रीगुरवे नमः। यस्य स्थित्या सत्यमिदं यद्भाति भानुरूपतः प्रियं पुत्रादि यत्प्रीत्या तस्मै श्रीगुरवे नमः। येन चेतयते हीदं चित्तं चेतयते नयं जाग्रत् स्वप्न सुषुप्त्यादि तस्मै श्रीगुरवे नमः। यस्य ज्ञानादिदं विश्वं न दृश्यं भिन्नभेदतः सदेकरूपरूपाय तस्मै श्रीगुरवे नमः। यस्य मतं तस्य मतं मतं यस्य न वेदसः अनन्यभावभावाय तस्मै श्रीगुरवे नमः। यस्य कारणरूपस्य कार्यरूपेण भाति यत् कार्यकारणरूपाय तस्मै श्रीगुरवे नमः। नाना यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकम् तारकं सर्वदा पद्भ्यः श्रीगुरुं प्रणमाम्यहम्। शिवे क्रुद्धे गुरुस्त्राता गुरौ क्रुद्धे शिवो नहि तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजेत्। वन्दे गुरुपदद्वन्द्वं वाङ्मनश्चित्तगोचरम् श्वेतरक्तप्रभाभिन्नं शिवशक्त्यात्मकं परम् गुकारं च गुणातीतं ऋकारं रूपवर्जितं गुणातीतस्वरूपं च यो दद्यात् स गुरुस्मृतः। अत्रिनेत्रः सर्वसाक्षी अचतुर्बाहुरच्युतः अचतुर्वदनो ब्रह्मा श्रीगुरुः कथितः प्रिये। अयं मयाञ्जलिर्बद्धो दयासागरवृद्धये यदनुग्रहतो जन्तु चित्रसंसारमुक्तिभाग्। श्रीगुरो परमं रूपं विवेकचक्षुषोमृतम् मन्दभाग्या न पश्यन्ति अन्धा सूर्योदयं यथा। श्रीनाथचरणद्वन्द्वं यस्यां दिशि विराजते तस्यै दिशि नमस्कुर्यात् भक्त्या प्रतिदिनं प्रिये। तस्यै दिशि सततमञ्जलिरेशार्ये प्रक्षेप्यते मुखरितो मधुपैर्बुधैश्च। जागर्ति यत्र भगवान् गुरुचक्रवर्ती विश्वोदयप्रलयनाटकनित्यसाक्षी। श्रीनाथादिगुरुत्रयं गणपतिं पीठात्रयं वैराग्यं
योगं पादयोगं दूतीत्रयं शाम्भवम् वीरेशाष्टचतुष्कषष्टि नवकं वीरावली पञ्चकं श्रीमन्मालिनी मन्त्र राजसहितं वन्दे गुरोर्मण्डलम् अभ्यस्तैः सकलैः सुदीर्घमनिलैर्व्याधिप्रदैर्दुष्करैः प्राणायामशतैरनेककरणैर्दुःखात्मदुःखैर्जयैः यस्मिन्नभ्युदिते विनश्यति बली वायुः स्वयं तत्क्षणात् प्राप्तुं तत्सहजं स्वभावमनीशं सेवात्वमेकं स्वदेशिकस्यैव शरीरचिन्तनं भवेदनन्तस्य शिवस्य चिन्तनं स्वदेशिकस्यैव नामकीर्तनं भवेदनन्तस्य शिवस्य कीर्तनम् यत्पादरेणुकणिका कापि संसारवारिदे सेतुवन्धाय तेनाथं देशिकं तमुपास्महे यत्पादानुग्रहं लब्ध्वा महदज्ञानमुत्सृजे तस्मै श्रीदेशिकेन्द्राय नमश्चाभीष्टसिद्धये पादाब्जं सर्वसंसार दावानलविनाशकं ब्रह्मरन्ध्रे सिताम्भोज मध्यस्थं चन्द्रमण्डले अकण्ठादित्रिरेखाब्जे सहस्रदलमण्डले हंसपार्श्वत्रिकोणे च स्मरेत्तन्मध्यगं गुरुम् सकलभुवनसृष्टिः कल्पिताशेषपुष्टिः निखिलनिगमदृष्टिः सम्पदां व्यर्थदृष्टिः अवगुणपरिमाष्टिः तत्पदार्थैकदृष्टिः भवगुणपरमेष्टिः मोक्षमार्गैकदृष्टिः सकलभुवनरङ्गा स्थापनास्तम्भयष्टिः सकरुणरसवृष्टिः तत्त्वमाला समष्टिः सकलसमयसृष्टिः सच्चिदानन्ददृष्टिः निवसतु मयि नित्यं श्रीगुरो दिव्यदृष्टिः अग्निशुद्धसमन्ताता ज्वालापरिचकाधिया मन्त्रराजमिमं मन्ये हर्निशं पातु मृत्युतः तदेजति तन्नेजति तद्दूरे तत्समीपके तदन्तरस्य सर्वस्य
तदु सर्वस्य बाह्यतः अजोऽहमजरोऽहं च अनादिनिधनं स्वयं अविकारश्चिदानन्द अणीयान् महतो महान् अपूर्वाणां परं नित्यं स्वयं ज्योतिर्निरामयं विरजं परमाकाशं ध्रुवमानन्दमव्ययम् श्रुतिः प्रत्यक्षमैतिह्य मनुमानश्चतुष्टयम् यस्य चात्मतपो वेद देशिकं च सदा स्मरन् मननं यद्भवं कार्यं तद्वदामि महामते साधुत्वं च मया दृष्ट्वा त्वयि तिष्ठति साम्प्रतम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः सर्वश्रुतिशिरोरत्ना विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं या एव सर्वसम्प्राप्तिस्तस्मै श्रीगुरवे नमः चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः स्थावरं जङ्गमं चैव तथा चैव चराचरं व्याप्तं येन जगत् सर्वं तस्मै श्रीगुरवे नमः ज्ञानशक्तिसमारूढस्तत्त्वमाला विभूषितः भुक्तिमुक्तिप्रदाताय तस्मै श्रीगुरवे नमः अनेकजन्म सम्प्राप्ता सर्वकर्मविदाहिने स्वात्मज्ञानप्रभावेण तस्मै श्रीगुरवे नमः न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वं ज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः मन्नाथ श्रीजगन्नाथो मद्गुरुस्त्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः ध्यानमूलं गुरुर्मूर्तिः पूजामूलं गुरुपदं मन्त्रमूलं गुरुर्वाक्यं मोक्षमूलं गुरुकृपा गुरोरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः सप्तसागरपर्यन्ता तीर्थस्नानादिकं फलं गुरोरङ्घ्रिपयो बिन्दुसहस्रांशेन दुर्लभम् हरौरुष्टे गुरुस्त्राता गुरौरुष्टेन कश्चन तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजेत् गुरुरेव जगत् सर्वं ब्रह्म विष्णु शिवात्मकं गुरोः परतरं नास्ति तस्मात् सम्पूजयेत् गुरुं ज्ञानं विज्ञानसहितं लभ्यते गुरुभक्तितः गुरोः परतरं नास्ति ध्येयोत्सौ गुरुमार्गिभिः यस्मात् परतरं नास्ति नेति नेतीति वै श्रुतिः मनसा वचसा चैव नित्यमाराधयेत् गुरुं गुरोः कृपाप्रसादेन ब्रह्म विष्णु सदाशिवा समर्था प्रभवादौ च केवलं गुरुसेवया देवकिन्नरगन्धर्वा पितरो यक्षचारणा
मुनयोऽपि न जानन्ति गुरुशुश्रूषणे विधिं। महाहंकारगर्वेण तपो विद्याबलान्विता संसारकुहरावर्ते घटयन्त्रे यथा घटा। न मुक्ता देवगन्धर्वा पितरो यक्षकिन्नरा ऋषयः सर्वसिद्धाश्च गुरुसेवा पराङ्मुखाः। ध्यानं शृणु महादेवी सर्वानन्दप्रदायकं सर्वसौख्यकरं नित्यं भुक्तिमुक्तिविधायकम्। श्रीमत्परब्रह्मगुरुं नमामि। श्रीमत्परब्रह्मगुरुं भजामि। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। नित्यं शुद्धं निराभासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं गुरुं ब्रह्म नमाम्यहम्। हृदम्बुजे कार्णिकमाध्यसंस्थे सिंहासने संस्थितदिव्यमूर्तिं ध्यायेत् गुरुं चन्द्रकलाप्रकाशम् चित्पुस्तकाभीश्च वरं दधानम् श्वेताम्बरं श्वेतविलेपपुष्पं मुक्ताविभूषं मुदितं द्विनेत्रं वामाङ्कपीठस्थितदिव्यशक्तिं मन्दस्मितं सान्द्रकृपानिधानम् आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधयुक्तं योगीन्द्रमीड्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं नमामि। यस्मिन् सृष्टिस्थितिध्वंस निग्रहानुग्रहात्मकं कृत्यं पञ्चविधं शाश्वत भासते तं नमाम्यहम्। प्रातः शिरसि शुक्लाब्जे द्विनेत्रं द्विभुजं गुरुं वराभययुतं शान्तं स्मरेत्तं नामपूर्वकम्। न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं शिवशासनतः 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 इदमेव शिवं त्विदमेव शिवं त्विदमेव शिवं त्विदमेव शिवं मम शासनतो मम शासनतो मम शासनतो मम शासनतः
एवं विधं गुरुं ध्यात्वा ज्ञानमुत्पद्यते स्वयं। तत्सद्गुरुप्रसादेन मुक्तोऽहमिति भावयेत्। गुरुदर्शितमार्गेण मनः शुद्धिं तु कारयेत्। अनित्यं खण्डयेत् सर्वं यत्किञ्चिदात्मगोचरम्। ज्ञेयं च सर्वस्वरूपं च ज्ञानं च मन उच्यते। ज्ञानं ज्ञेयसमं कुर्यान् नान्यः पन्था द्वितीयकः। एवं श्रुत्वा महादेवी गुरुनिन्दां करोति यः स याति नरकं घोरं यावच्चन्द्रदिवाकरौ। यावत् कल्पान्तको देहस्तावदेव गुरुं स्मरेत्। गुरुलोको न कर्तव्यः स्वच्छन्दो यदि वा भवेत्। हुङ्कारेण न वक्तव्यं प्राज्ञै शिष्यै कथञ्चन। गुरोरग्रे न वक्तव्यमसत्यं च कदाचन। गुरुं त्वं प्रत्युत्कृत्य गुरुं निर्जित्य वा ततः। अरण्ये निर्जले देशे स भवेत् ब्रह्मराक्षसः। मुनिविपन्नगैर्वापि सुरैर्वा शापितो यदि। कालमृत्युभयाद्वापि गुरुरक्षति पार्वती। अशक्ता हि सुराद्याश्च अशक्ता मुनयस्तथा। गुरुशापेन ते शीघ्रं क्षयं यान्ति न संशयः। मन्त्रराजमिदं देवी गुरुरित्यक्षरद्वयम्। स्मृतिवेदार्थवाक्येन गुरुः साक्षात् परं पदम्। श्रुतिस्मृति अविज्ञाय केवलं गुरुसेवकाः। ते वै सन्न्यासिनः प्रोक्ता इतरे वेषधारिणः। नित्यं ब्रह्म निराकारं निर्गुणं बोधयेत् परं। सर्वं ब्रह्म निराभासं दीपो दीपान्तरं यथा। गुरोः कृपाप्रसादेन आत्मारामं निरीक्षयेत्। अनेन गुरुमार्गेण स्वात्मज्ञानं प्रवर्तते। आब्रह्मस्तम्भपर्यन्तं परमात्मस्वरूपकं। स्थावरं जङ्गमं चैव प्रणमामि जगन्मयं। वन्देऽहं सच्चिदानन्दं भेदातीतं सदा गुरुं। नित्यं पूर्णं निराकारं निर्गुणं स्वात्मसंस्थितं। परात्परतरं ध्येयं नित्यमानन्दकारकं। हृदयाकाशमध्यस्थं शुद्धस्फटिकसन्निभम्। स्फटिकप्रतिमारूपं दृश्यते दर्पणे यथा। तथात्मनि चिदाकारम् आनन्दं सोऽहमित्युत। अङ्गुष्ठमात्रपुरुषं ध्यायतश्चिन्मयं हृदि। तत्र स्फुरति भावो यः शृणुतं कथयाम्यहम्। अगोचरं तथा गम्यं नामरूपविवर्जितं। निःशब्दं तद्विजानीयात् स्वभावं ब्रह्म पार्वती। यथा गन्धः स्वभावेन कर्पूरकुसुमादिषु शीतोष्णादिस्वभावेन तथा ब्रह्म च शाश्वतं। स्वयं तथा विदो भूत्वा स्थातव्यं यत्र कुत्रचित्। कीटभ्रमरस्तत्र ध्यानं भवति तादृशम्। गुरुध्यानं तथा कृत्वा स्वयं ब्रह्ममयो भवेत्। पिण्डे पदे तथा रूपे मुक्तोऽसौ नात्र संशयः। पार्वत्युवाच पिण्डं किं तु महादेवं पदं किं समुदाहृतं। रूपातीतं च रूपं किम् एतदाख्याहि शङ्कर। श्रीमहादेव उवाच पिण्डं कुण्डलिनी शक्तिः पदं हंसमुदाहृतं। रूपं बिन्दुरिति ज्ञेयं
रूपातीतं निरञ्जनं पिण्डे मुक्ता पदे मुक्ता रूपे मुक्ता वरानने रूपातीते तु ये मुक्ता ते मुक्ता नात्र संशयः स्वयं सर्वमयो भूत्वा तत्तत्त्वं विलोकयत् परात् परतरं नान्यत् सर्वमेतन्निरालयम् तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जितम् एकाकी निःस्पृहः शान्तस्तिष्ठासेत् तत्प्रसादतः लब्धं वा धनवा लब्धम् अथवा बहुलं तथा निष्कामेनैव भोक्तव्यं सदा सन्तुष्टचेतसा सर्वज्ञपदमित्याहुः देहि सर्वमयो बुधा सदानन्दः सदा शान्तो रमते यत्र कुत्रचित् यत्रैव तिष्ठते सोऽपि स्वदेशः पुण्यभाजनं मुक्तस्य लक्षणं देवी तवाग्रे लपितं मया उपदेशस्तथा देवी गुरुमार्गेण मुक्तिदः गुरुभक्तिस्तथा ध्यानं सकलं तव कीर्तितम् अनेन यत् भवेत् कार्यं तद्वदामि महामते लोकोपकारकं देवी लौकिकं तु न भावयेत् लौकिकात् कर्मणो यान्ति ज्ञानहीना भवार्णवम् ज्ञानी तु भावयेत् सर्वं कर्म निष्कर्म यत्कृतम् इदं तु भक्तिभावेन पठते शृणुते यदि लिखित्वा तत्प्रदातव्यं तत्सर्वं सफलं भवेत् गुरुगीतात्मकं देवी शुद्धतत्त्वं मयोदितं भवव्याधिविनाशार्थं स्वयमेव जपेत् सदा गुरुगीताक्षरैकं तु मन्त्रराजमिमं जपेत् अन्ये च विविधा मन्त्रा कलां नार्हन्ति षोडशीम् अनन्तफलमाप्नोति गुरुगीता जपेन तु सर्वपापप्रशमनं सर्वदारिद्र्यनाशनं कालमृत्युभयमहरं सर्वसङ्कटनाशनं यक्षराक्षसभूतानां चोरव्याघ्रभयापहम् महाव्याधिहरं सर्वं विभूतिसिद्धिदं भवेत् अथवा मोहनं वश्यं स्वयमेव जपेत् सदा वज्रासने च दारिद्र्यं पाषाणे रोगसम्भवः मेदिन्यां दुःखमाप्नोति काष्ठे भवति निष्फलम् कृष्णाजिने ज्ञानसिद्धिर्मोक्षश्रीव्याघ्रचर्मणे कुशासने ज्ञानसिद्धि सर्वसिद्धिस्तु कम्मले कुशैर्वा दुर्वया देवी आसने शुभ्रकम्मले उपविश्य ततो देवी जपेदेकाग्रमानसः ध्येयं शुक्लं च शान्त्यर्थं वश्ये रक्तासनं प्रिये अभिचारे कृष्णवर्णं पीतवर्णं धनागमे उत्तरे शान्तिकामस्तु वैश्ये पूर्वमुखो जपेत् दक्षिणे मारणं प्रोक्तं पश्चिमे च धनागमः मोहनं सर्वभूतानां बन्धमोक्षकरं भवेत् देवराजप्रियकरं सर्वलोकवशं भवेत् सर्वेषां स्तम्भनकरं गुणानां च विवर्धनं दुष्कर्मनाशनं चैव सुकर्मसिद्धिदं भवेत् असिद्धं साधयेत् कार्यं नवग्रहभयापहं दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकम् सर्वशान्तिकरं नृत्यं तथा वन्द्यासु पुत्रदम् अवैधव्यकरं स्त्रीणां सौभाग्यदायकं सदा आयुरारोग्यमैश्वर्य पुत्रपौत्रप्रवर्धनम् अकामतः स्त्रीविधवा जपान्मोक्षमवाप्नुयात् अवैधव्यं सकामातु
लभते चान्यजन्मनि सर्वदुःखभयं विघ्नं नाशयेच्छापहारकम् सर्वबाधाप्रशमनं धर्मार्थकाममोक्षदं यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं कामितस्य कामधेनुः कल्पना कल्पपादपः चिन्तामणिश्चिन्तितस्य सर्वमङ्गलकारकम् मोक्षहेतुर्जपे नित्यं मोक्षश्रियमवाप्नुयात् भोगकामो जपेद्योऽस्मै तस्य कामफलप्रदम् जपेच्छाक्तश्च सौरश्च गाढपत्यश्च वैष्णवः शैवश्च सिद्धिदं देवी सत्यं सत्यं न संशयः अथ काम्यजपे स्थानं कथयामि वरानने सागरे वा सरित्तीरे अथवा हरिरालये शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटे च धात्रीमूले वा मठे वृन्दावने तथा पवित्रे निर्मले स्थाने नित्यानुष्ठानतोऽपि वा निर्वेदनेन मौनेन जपमेतं समाचरेत् श्मशाने भयभूमौ तु वटमूलान्तिके तथा सिद्ध्यन्ति धौत्तरे मूले च्यूतवृक्षस्य सन्निधौ गुरुपुत्रो वरं मूर्खस्तस्य सिद्ध्यन्ति नान्यथा शुभकर्माणि सर्वाणि दीक्षाव्रततपांसि च संसारमलनाशार्थं भवपाशनिवृत्तये गुरुगीताम्भसि स्नानं तत्त्वज्ञः कुरुते सदा स एव च गुरुः साक्षात् सदा सद्ब्रह्मवित्तमः तस्य स्थानानि सर्वाणि पवित्राणि न संशयः सर्वशुद्धः पवित्रोऽसौ स्वभावाद्यत्र तिष्ठति तत्र देवगणाः सर्वे क्षेत्रे पीठे वसन्ति आसनस्थः शयानो वा गच्छतिष्ठन् वदन्यपि अश्वारूढो गजारूढः सुप्तो वा जागृतोऽपि वा शुचिस्माश्च सदा ज्ञानी गुरुगीता जपेन तु तस्य दर्शनमात्रेण पुनर्जन्म न विद्यते समुद्रे च यथा तोयं क्षीरे क्षीरं घृते घृतं भिन्ने कुम्भे यथाकाशस्तथात्मा परमात्मनि तथैव ज्ञानी जीवात्मा परमात्मनि लीयते ऐक्येन रमते ज्ञानी यत्र तत्र दिवानिशम् एवं विधो महामुक्तः सर्वदा वर्तते बुधः तस्य सर्वप्रयत्नेन भावभक्तिं करोति यः सर्वसन्देहरहितो मुक्तो भवति पार्वती भुक्तिमुक्तिद्वयं तस्य जिह्वाग्रे च सरस्वती अनेन प्राणिनः सर्वे गुरुगीता जपेन तु सर्वसिद्धिं प्राप्नुवन्ति भुक्तिं मुक्तिं न संशयः सत्यं सत्यं पुनः सत्यं धर्मसाङ्ख्यं मयोदितं गुरुगीता समं नास्ति सत्यं सत्यं वरानने एको देव एकधर्मः एकनिष्ठा परं तपः गुरो परतरं नान्यं नास्ति तत्त्वं गुरो परम् माता धन्या पिता धन्यो धन्यो वंशः कुलं तथा धन्या च वसुधा देवी गुरुभक्तिः सुदुर्लभा शरीरमिन्द्रियं प्राणश्चार्थः स्वजनबान्धवा माता पिता कुलं देवी गुरुरेव न संशयः आकल्पजन्मना कोट्या जपव्रततपः क्रियाः तत्सर्वं सफलं देवी गुरुसन्तोषमात्रतः विद्या तपोबलेनैव मन्दभाग्याश्च ये नराः गुरुसेवां न कुर्वन्ति
सत्यं सत्यं वरानने। ब्रह्म विष्णु महेशाश्च देवर्षि पितृकिन्नराः सिद्धचारण यक्षाश्च अन्येऽपि मुनयो जनाः। गुरुभावं परं तीर्थं मन्यतीर्थं निरर्थकं। सर्वतीर्थाश्रयं देवी पादाङ्गुष्ठं च वर्तते। जपेन जयमाप्नोति चानन्तफलमाप्नुयात्। हीनकर्म त्यजन् सर्वं स्थानानि चाधमानि च। जपं हीनासनं कुर्वन् हीनकर्मफलप्रदम्। गुरुगीताप्रयाणे वा सङ्ग्रामे रिपुसङ्कटे। जपं जयमवाप्नोति मरणे मुक्तिदायकम्। सर्वकर्म च सर्वत्र गुरुपुत्रस्य सिद्ध्यति। इदं रहस्यं नो वाच्यं तवाग्रे कथितं मया। सुगोप्यं च प्रयत्नेन मम त्वं च प्रियात्विति। स्वामी मुख्य गणेशादि विश्वादीनां च पार्वती। मनसापि न वक्तव्यं सत्यं सत्यं वदाम्यहम्। अतीव पक्वचित्ताय श्रद्धा भक्तियुताय च प्रवक्तव्यमिदं देवी ममात्मासि सदा प्रिये। अभक्ते वञ्चके धूर्ते पाखण्डे नास्तिके नरे। मनसापि न वक्तव्या गुरुगीता कदाचन। इति स्कन्दपुराणे उत्तरखण्डे ईश्वर-पार्वती संवादे गुरुगीता समाप्ता। श्रीगुरुदेव दत्तात्रेयार्पणमस्तु। ॐ शान्तिः शान्तिः शान्तिः।